ॐ श्रीगणेशाय नमः ॐ अन्नपूर्णाये नमः अथ श्री अन्नपूर्णाष्टोत्तरशत्नामावली ॐ शिवायै नमः ॐ देव्यै नमः ॐ भीमायै नमः ॐ पुष्ट्यै नमः ॐ सरस्वत्यै नमः ॐ सर्वज्ञाय नमः ॐ पार्वत्यै नमः ॐ दुर्गाय नमः ॐ सर्वाण्यै नमः ॐ शिवल्लभाय नमः ॐ वेदविद्यायै नमः ॐ महाविद्यायै नमः ॐ विद्यादात्र्यै नमः ॐ विशारदायै नमः ॐ कुमार्यै नमः ॐ त्रिपुरायै नमः ॐ बालायै नमः ॐ लक्ष्म्यै नमः ॐ स्त्रिय नमः ॐ भैहारिण्यै नमः ॐ भवान्यै नमः ॐ विष्णुजनन्यै नमः ॐ ब्रह्मादिजनन्यै नमः ॐ गणेशजनन्यै नमः ॐ शक्त्यै नमः ॐ कुमार्जनन्यै नमः ॐ शुभाय नमः ॐ भोगप्रदायै नमः ॐ भगवत्यै नमः ॐ भक्ताभिस्प्रदायिन्यै नमः ॐ भवरोगहरायै नमः ॐ भव्यायायै नमः ॐ शुभ्रायै नमः ॐ परमममङ्गलाय नमः ॐ भवान्य नमः ॐ चञ्चलायै नमः ॐ गौर्यै नमः ॐ चारुचन्द्रकलाधरायै नमः ॐ विशालाक्ष्यै नमः ॐ विश्वमात्रे नमः ॐ विश्ववन्ध्याय नमः ॐ विलासिन्यै नमः ॐ आर्यायै नमः ॐ कल्याणनीलयायै नमः ॐ रुद्राण्यै नमः ॐ कमलासनायै नमः ॐ शुभप्रदायै नमः ॐ शुभावर्ताय नमः ॐ मृत्पिन्पयोधराय नमः ॐ अम्बायै नमः ॐ सहार्मथन्यै नमः ृडान्यै नमः ॐ शर्वमङ्गलाय नमः ॐ विष्णुसंसेवितायै नमः ॐ सिद्धायै नमः ॐ ब्रह्माण्यै नमः ॐ शूरसेवितायै नमः ॐ परमानन्ददायै नमः ॐ शान्त्यै नमः ॐ परमानन्दरूपिण्यै नमः ॐ परमानन्दजनन्यै नमः ॐ परायै नमः ॐ आनन्दप्रदायिन्यै नमः ॐ परोपकारनिरताय नमः ॐ परमायै नमः ॐ भक्तवत्सलायै नमः ॐ पूर्णचन्द्राभवद्नाय नमः ॐ पूर्णचन्द्रनिभांसुकाय नमः ॐ शुभलक्षणसम्पन्नाय नमः ॐ शुभानन्दगुणावणाय नमः ॐ शुभसौभाग्यनिलयायै नमः ॐ शुभदायै नमः ॐ रतिप्रियायै नमः ॐ चण्डिकायै नमः ॐ चण्डमथन्यै नमः ॐ चण्डदर्पनिवारिण्यै नमः ॐ मार्ताण्डनयनायै नमः ॐ सात्वय नमः ॐ चन्द्राग्निनयनाय नमः ॐ सत्यै नमः ॐ पुण्डरीकहरायै नमः ॐ पूर्णायै नमः ॐ पुण्यदायै नमः ॐ पुण्यरूपिण्यै नमः ॐ मायतितायै नमः ॐ श्रेष्ठमायायै नमः ॐ श्रेष्ठधर्मायै नमः ॐ आत्मवन्दितायै नमः ॐ असृष्ट्यै नमः ॐ सङ्गर्हितायै नमः ॐ सृष्टिहेतवे नमः ॐ कपर्दिन्यै नमः ॐषरुढाय नमः ॐ शूलहस्तायै नमः स्थितिसहारकारिण्यै नमः ॐ वन्दस्मिताय नमः ॐ स्कन्दमात्रे नमः ॐ शुद्धचिताय नमः ॐ मुनिस्तुतायै नमः ॐ महाभगवत्यै नमः ॐ दक्षायै नमः ॐ दक्षाध्वर्विनाशिन्यै नमः ॐ सर्वार्थदात्रे नमः ॐ सावित्रे नमः ॐ सदाशिवकुटुम्बिन्यै नमः ॐ नित्यसुन्दरसर्वाङ्गय नमः ॐ सच्चिदानन्दलक्षणायै नमः ॐ अन्नपूर्णाय नमः ॐ नमः ॐ पार्वत्यै नमः इति श्री अन्नपूर्णाष्टोत्तर